नाम शिवानी अहम अष्ट कक्षायां पठामि अहम अहिल्या विषये वदिष्यति मम विद्यालयस्य नाम श्रीवल्लभाश्रम एम सी एम कोथारी इंटरनेशनल गर्ल्स रेसिडेंशियल स्कूल किल्ला पांडी तपस्वी समाज गौतम उच्चैः अवदत् सः आरब्धवान् दुष्टेन देवराजेन मम भार्यायाः अपमानः कृतः इन्द्रः एषः अपराधः न केवलम् अहिल्यस्य विरुद्धम् अपि तु मम विरुद्धम् अपि अस्ति इदं पवित्र श्रीवर्णावमानो अपि आश्रमः पवित्रः च तथा च ऋषि समुदायस्य दुर्बलताम् अपि उपहास्यति सम यदि द्रोणितः इन्द्रः यदि एषः अपराधः न दण्डयते तर्हि पृथ्व्यां कापि स्त्रियाः दण्डः भविष्यति पतिव्रता न सुरक्षिता भविष्यति न मुनिः आदरः भविष्यति न आश्रमः पतिव्रता न तिरश्चितः तपः सर्वे यूयं प्रबुद्धाः मुक्ताः तथा न्यायपूर्णचिन्ते कर्तुं समर्थं चित्त अनुभवः तपः इच्छति अपि अन्तः अविष्टः नासेत् स आत्मनः प्रति विरक्तम् अनुभवति लक्ष्मणः समयस्य कर्णे अतीव मृदुना अवदत् अहिल्या विश्वामित्रस्य हृदयस्य प्रत्येकं तन्तुम् आदरः जातं रामः वस्तुत तस्य एव इति दिशि चित्तयं गुरुः विश्वामित्रस्य तानः जनान् साक्षात् भविष्यति इदरस्य दुष्टेन गुणितेन कितेन एतत् शरीरं भुक्तम् आसीत् अहिल्याः स्वाभिमानः परिष्कारः सौन्दरस्य भावः तस्य चरित्रं चित्रं सर्वं भगनि आसीत् सन्तगुणं भृतारं भविष्यति सः केवलं श्रेष्यति यत् सः जनकपुरं नेतुं स्थाने किमरयम् अत्र आनयति सिद्धार्थमाता निर्गतम् एव अहिल्या कथा किमरथं प्रारब्धवान् किमरथम् अन्तमाः त्रयः दिनान् यावत् ते अहिल्या विरुद्धं कृत्वानि अत्याचाराणि रेखाङ्कयन्ति कुरु किम् इच्छाति कार्यस्य समयः आगतः आसीत् रामः निर्णयं प्राप्तवान् आसीत् ऋषिवरः किं माया अहिल्यादेवी समक्ष उपस्थितः अनुमन्तं या धन्यवादः।